श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं भावये कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु वाग्देव्यै नमः। ॐ अग्निमीळे पुरोहितं यज्ञस्य देवमृत्युजम् होतारं रत्नधातमम् इषेत्वोजे त्वा वायवस्तो देवो वत्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे। अग्न आयाहि वीतये कृणानो हव्यदातये निहोता सत्सि बर्हिषि शन्नो देवीरविष्टय आपो भवन्तु वीतये शय्योरविश्रवन्तु नः। कृणुष्वपाजः प्रसिद्धिन्न पृथ्वीं याहि राजे वामवाकुम् इवेन कृष्वीमनुप्रसिद्धिन्द्रूणानोस्तासि विद्य रक्षसस्तविष्टैः तव भ्रमास आशुया पतन्त्यनुस्पृशदृशदाशोषुचानः तवोगुष्यग्ने जुह्वा पतङ्गान् सन्नितो विसृज विश्वगुल्काः प्रतिस्पशो विसृजतो नितमो भवा वायुर्विशो अस्या अदब्धः यो नो दूरे अगशगुंसो यो अन्त्यग्ने माकिष्टे व्यतिराददर्शीत् उदग्ने तिष्ठ प्रदत्यातनुष्वन्यमित्रागुम्पोषदादिग्महेते यो नो अरादिगुं समिदान चक्रे नीचातन्दक्षत सन्न शुष्कम् ऊर्ध्वोपम प्रतिविद्यात्यस्मदा विष्णुष्वदैर्यान्यग्ने अवस्थिरातनुयातु जूनाञ्जामिमजामिं प्रमृणीहि शत्रून् स ते जानाति सुमतीयविष्टय इव ते ब्रह्मणे गातुमैरत् विश्वान्यस्मै सुदिनानि रायोद्युम्नान्यर्यो विदुरो अभिद्योत् सेदग्ने अस्तु सुभगः सुधानुर्यस्त्वा नित्येन हविषाय उक्तैः पिप्रीषति स्व आयुषि दुरोणे विश्वे तस्मै सुदिना सा सदिष्टिः अर्चामि ते सुमतिं गोश्यर्वाक्सन्ते वावाता जरतामि यङ्गीः स्वश्वास्वासुरतामज्जये मास्मे क्षत्राणि धारयेरनुद्यून् इभिरद्बाहूर्याचरेदु पद्मन् दोषावन्तस्तीति वागुं समनुद्यून् क्रीडन्तस्त्वा सुमनसः सपेमाभिद्युम्नातस्ति वागुं सोजनानाम् यश्वाश्वस्वस्सु हिरण्यो अग्न उपयाति वसुमतारथेन तस्य त्राता भवति तस्य सखायस्त्र आदित्यमानुषग्जुजोषत् महोर्जामि बन्धुतावचो विस्तन्मा पितुर्गोतमादन्वियाय स्वन्नो अस्य वचसस्ति कीर्तिहोतर्यविष्टशुक्रतोतमूनाः अस्वप्नजस्तरणयः सुषेवा अदन्द्रासो वृका अश्वनिष्ठाः ते पायवः सद्रियञ्जो निषद्याग्ने तमनः पान्त्वमूर ये पायवो मामधेयन्ते अग्ने पश्यन्तो अन्धन्दुरितादरक्षन् प्ररक्षतान् सुकृतो विश्ववेदादिप्सन्त इद्विभवो नाह देवुः त्वया वयगुं सदस्यस्तोतास्तव प्रणीत्यश्यामवाजान् उभाषगुंसा सूदय सत्यता तेनुष्टुया कृणुत्यक्षयान् अयाते अग्ने समिधा विदेम प्रतिस्तोमगुं शक्ष्यमान् गृहाय जहाशसो रक्षसः पाह्यस्मान् गृहो निदो मित्रमहो अवद्यात् रक्षो घनं वाजिनमाजिगर्मि मित्रं प्रतिष्ठमुपयामि शर्म शिशानो अग्निकरविः समिद्धः स नो दिवासरिषः पातु नक्तम् विज्योतिषा बृहताभात्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्माया सहते दुरे वाशिषीते शृङ्गे रक्षसे विनिक्षे उदस्वानासो विविशन्त्वग्ने स्तिग्मायुधा रक्षसे हन्तबाहु इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रन्नरो नेमदिता हवन्ते यत्पार्यायुनजते धियस्ताः शूरो नृषादाशवशश्चकान आगोमतिव्रजे भजात्वन्नः इन्द्रियाणि शतक्रतो याते जनेषु पञ्चषु
इन्द्रतानि आवृणे अनुतेदायि मह इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहो यजत्रेन्द्रदेवे विरणुते निषक्ये आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिर्गदीर्घश्रुतम इन्द्रस्य घर्मो अधिः आमासु पक्वमैलय आसूर्यगुं रोहयो द्वि गर्मन्न सामन्दवदासु वृक्तिभिर्जुष्टं गिर्वनसे गिरः इन्द्रमिद्गादिनो बृहदिन्द्रमर्केभिरर्किनः इन्द्रं वाणीरनूषद गायन्ति त्वा गायत्रिणोच्यन्त्यर्कमर्गिणः ब्रह्माणस्वाशतक्रत उद्वपुंशमिव येमिरे अहुम्भो मुचे प्रवरे मामनीषामोशिष्टदावन्ने सुमतिं गृणानाः इदमिन्द्र प्रतिहव्यं गृहाय सत्याः सन्तु यजमानस्य कामाः विवेशयन्मादिशना जजानस्तवै पुरा पार्यादिन्द्रमन्नः अगुम्भसो यत्र पीपरद्यथा नो नावेवयान्तमुभये हवन्ते प्रसम्राजं प्रथममध्वराणामगुम्भो मुचं वृषभं यज्ञियानाम् अपान्नपादमश्विना हयन्तमस्मिन्नर इन्द्रियं दत्तमोजः विन इन्द्रमृदो जहिनीचायच्च पृतन्यतः अधस्पदन्तमीं कृधियो अस्माकुम् अभिदासति इन्द्रक्षत्रमभिवाममोजो जायता वृषभचर्षणीनाम् अपानुतो जनममित्रयन्तमुरुन्देवेभ्यो अकृणोरुलोकम् मृगो न भीमः कुचरो गिरिष्टा परावत आजगामा परस्याः सृगुं सगुंशाय पविमिन्द्रदिग्मं विशत्रून् ताडि विमृदोऽनुदस्व विशत्रून् विमृदोऽनुद विवृतस्य हनूरुज विमन्युमिन्द्रमामितो मित्रस्याभिदासतः त्रातारमिन्द्रमवितारमिन्द्रकुं हवे हवे सुवकुं शूरमिन्द्रम् पुरेण शक्रं पुरुहूतमिन्द्रज्ञ स्वस्ति नो मघवादात्विन्द्रः माते अस्यागुं सगसा वन्परिष्टावगाय भूमहरिवः परादै त्रायस्वनो वृके विर्वरूदैस्तव प्रियाय शूरिषुष्याम अनवस्ते रथमश्वाय तक्षन्त्वष्टावज्रं पुरुहूतद्युमन्तम् ब्रह्माण इन्द्रं महयन्तो अर्कैरवर्तयन्नरये हन्तवाहु वृष्णे यत्ते वृषणो अर्कमज्जानीन्द्रग्रावानो अतिथिः सजोषाः अनश्वासो ये पवयो रथा इन्द्रेषिता अभ्यवर्तन्त दस्यून् यद इन्द्रपयामहे ततो नो अमहेन्द्री मघवञ्चक्तितवतन्न भूतये विद्विषो विमृदो जयि स्वस्तिदा विषस्पतिर्वृत्रः विमृदो वशी वृषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः महागुम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् वेद्यि तयोषा इन्द्रशकनो मरुद्भिः सोमं बिभवृत्रहञ्चूर विद्वान् जहि शत्रुपुंरवमृतोऽनुदस्वातापयं कृणहि विश्वतो नः ये देवाः पुरःसदोऽग्निनेत्रा दक्षिणसदो यमनेत्रा पश्चात्सदसमितृनेत्रा उत्तरसदो वरुणनेत्रा उपरिषदो बृहस्पतिनेत्रा रक्षो गणस्तेन पान्तु तेनो वन्तु तेभ्यो नमस्तेभ्यः स्वाहाग्ने रक्षोऽग्ने स्वाहा यमाय सवित्रे वरुणाय बृहस्पतये दुवस्वते रक्षोऽग्ने स्वाहा अग्निरायुष्मान् स वनस्पतिभिरायुष्मान् तेन त्वायुषायुष्मन्तं करोमि सोम आयुष्मान् स ओषधीभिर्यज्ञायुष्मान् स दक्षिणाभिर्ब्रह्मायुष्मन् तद्ब्राह्मणैरायुष्मद्देवा आयुष्मन्तस्ते मृतेनायुष्मन्तस्तेन त्वायुषायुष्मन्तं करोमि यावामिन्द्रावरुणाय तव्यादनोस्तये ममनुमहसो मुञ्चनं यावामिन्द्रावरुणा सहस्या रक्षस्या तेजस्या तनोस्तये ममनुमहसो मुञ्चनं यो वामिन्द्रावरुणा भग्नौ श्रामस्तं वामेतेनावयजे यो वामिन्द्रावरुणा दिवात्सु पशुषु चतुष्पात्सु कोष्ठे गृहेषु ओषधीषु वनस्पतिषु श्रामस्तं वामेतेनावयजे अग्ने यशस्विने ममर्पयेन्द्रावतीमपचितिमिभावः अयं मूर्धा परमेष्ठी सुवर्चा समानानामुत्तमश्लोको अस्तु भद्रं पश्यन्त उपसेतुरग्रे तपो दीक्षा मृषयः सुवर्विदः
ततः क्षत्रम् बलमोजश्च जातम् तदस्मै देवाभिषन्नमन्तो धाता विधाता परमोदसन्तृक् प्रजापतिः परमेष्टि विराजा स्तोमाश्चन्दागुंसि निविदोम आहुरे तस्मै राष्ट्रमभिसन्नमाम अभ्यावर्तत्वमुपमेत साकमयगुं शास्ताधिपतिर्वोऽससु अस्य विज्ञानमनुसकुं प्रपद्वम् पश्चादनुजीवात सर्वे ऋताशाड्ऋततामाग्निर्गन्धर्वस्तस्यौषधयोऽप्सरसऊर्जो नाम सहितं ब्रह्मक्षत्रं पादुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा ताभ्य स्वाहा सर्वंगिरो विश्वसामा सूर्यो गन्धर्वस्तस्य मरीचयोऽप्सरस आयुवः शुशुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो वेकुरयो भुजुः सुवर्णो यज्ञो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तवा प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य सामान्यप्सरसो वह्नयगिशिरो विश्वव्यजावातो गन्धर्वस्तस्यापोऽप्सरसो मुदा भुवनस्य पते यस्य बहुपरिगृहादिगच स नो रास्वाज्यानि गुंरायस्पोषगुं सुवीर्यगुं संवत्सरीणागस्वस्तिम् परमेश्वरिपतिर्मृत्युर्गन्धर्वस्तस्य विश्वमप्सरसो भुवः सुक्षितिः सुभूतिर्भद्रगत्सुवर्वान् पर्जन्यो गन्धर्वस्तस्य विद्युतोऽप्सरसो रुचो दूरे हेतिरमृटयो मृत्युर्गन्धर्वस्तस्य प्रजा अप्सरसो वीरुवश्चारुग्यपणकाशी कामो गन्धर्वस्तस्यादयोऽप्सरसश्चोचयन्तीर्नाम स इदं ब्रह्मक्षत्रं पादुता इदं ब्रह्मक्षत्रं पान्तु तस्मै स्वाहा स्वाहा सनो भुवनस्य पते यस्य त उपरिगृहादिगच गुरुब्रह्मणेऽस्मै क्षत्राय महिशर्म यच्च नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सतः कृतं तेभ्यः सर्पेभ्यो नमः या इषवो या दुधानानां ये वा वनस्पति कुम्रणो ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः अयं पुरो हरिकेशः सूर्यरश्मिस्तस्य रथकृत्स्वस्य रथौ याश्च सेनानि ग्रामण्यो पुञ्जिकस्थला च कृतस्थला चाप्सरसौ यादुधाना हेटी रक्षागुंसि प्रहेतिरयं दक्षिणा विश्वकर्मा तस्य रथस्मनश्च रथे चित्रश्च सेनानि ग्रामण्यो मेनका च सहजन्या चाप्सरसौ दंष्णवपशवो हेति पौरुषेयो वधप्रहेतिरयं पश्चाद्विश्वव्यजास्तस्य रथप्रोतश्चासमर सेनानि ग्रामण्यो प्रम्लोचन्ति चानुम्लोचन्ति चाप्सरसो सर्पाहेतिर्जाग्रापहेतिरयमुत्तरात् संयत्तसुस्तस्य सेनतिश्च सुषेणश्च सेनानि ग्रामण्यो विश्वाची च घृताची चाप्सरसा वापो हेतिर्वातप्रहेतिरयमुपर्यत्वात्मसुस्तस्यताक्षरश्चारिष्टनेमिश्च सेनानि ग्रामण्या उर्वशी च पूर्वजिच्चाप्सरसौ विद्युद्वेतिरवस्फूर्जन् दिस्तेभ्यो नमस्ते नो मृडयन्तु ते यन्तिष्मो यश्च नोद्वेष्टितं भोजं वे ददामि आशुशिशानो वृषभो न युग्मो गणागणः क्षोभनश्च ऋषणीनां संक्रन्दनो निविषये कवीरः शतकुं सेनायत्साकमिन्द्रः संक्रन्दनेन निविषेण जुष्णुना युक्कारेण दुश्चवनेन दृष्टुना तदिन्द्रेण जयतसहध्वंयुधो नरविशुवस्तेन वृष्णाः स इषुवस्तैर्सनिशङ्किर्वशीसर्गस्रष्टा स युध इन्द्रो गणेन सगुं सृष्टजित्सोमपापाकुशद्योर्ध्वदन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारतेन रक्षोभामित्रागुम् अपपादमानः प्रभञ्जन् सेनाः प्रमुनो युधाजयन्नस्माकमेत्य वितारतानाम् गोत्रविदं गोविदं वज्रवाहुञ्जयन्तमस्म प्रमुनन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायोऽनुसगुं रवध्वम् बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमान उग्रः अविवीरो अभिषद्वासहोजा चैत्रमिन्द्रतमादिष्टकोविद अभिगोत्राणि सहसा गाहमानो रायो वीरशतमन्युरिन्द्रः दुष्टमनप्रजनाषाढयुध्योऽस्माकं सेनामवतुर्ययुषु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः
देवसेनानामभिवन्द्यतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शब्द उग्रम् महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रसमृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तो अस्माकं वीरा उत्तरैव भवन्तस्मानुदेवा अवगाहवेषु उद्धर्षयमगवन्नायुधान्युत्सत्पनां मामकानां महागुंसि उत्कृत्रहन्वादिनां वादिनान्युत्कथानां जयतामेतु घोषः उपप्रेतवेदानरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वना दृश्या यथा सदा अवसृष्टा परापदशरभ्ये ब्रह्मसकुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोक्षिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्तान् पुरोर्वरीयो वरिवस्ते अस्मदेन्दन्त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमाराभिषिका इव इन्द्रो नस्तत्र पुत्रः विश्वाः शर्म यच्छतु चञ्च मे वयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे बलश्च मे द्रविणञ्च मे यन्ता च मे दत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे रामयश्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे अमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुषा च मे सुदिनं च मे ममाग्ने वर्तो विगवेश्वस्तु वयन्तेन्दानास्तनुवं मह्यन्नमन्तां प्रतिशतस्रस्त्वयाध्यक्षेण पृतनाजयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगो भवस्तु मह्यं वातः पवतां रामे अस्मिन् मयि देवाग्रविनमायजन्तां मय्याशीरस्तु मयि देवहूतिः दैव्या होतारामनिषण्डपूर्वेरिष्टा स्यामतनुवासु वीराः मह्यं यजन्तु मम यानि हव्याकूतिः सत्या मनसो मे अस्तु ये नो मानिकाः कथमच्चनाहं विश्वे देवासो अधिवोचता मे देवी षडुर्भिरुणकृणोत विश्वे देवास इह वीरयध्वम् मास्महि प्रजया मातनोर्मिर्मारतामद्विषते सोमराजन् अग्निर्मन्युं प्रतिनुदन् पुरस्तादब्धो गोपा परिपाहिनस्त्वम् प्रत्यञ्चोयन्तु निषुतः पुनस्ते महिषां चित्तं प्रबुधा विनेशते धाता धातॄणां भुवनस्य यस्पतिर्देवगुं सवितारमभिमातिशाहम् इमं यज्ञमश्विनो वा बृहस्पतिर्देवान्तु यजमानन्यर्तात् पुरुव्यजानो महिषः शर्म यगुं सदस्मिन् हवे पुरुहूतः पुरुक्षो स न प्रजायै हर्यश्वगृहेन्द्रमानो रीरिषो मापराताः येन सपत्ना व्रते भवन्निन्द्राग्निभ्यामवपातामहेतान् वसवो रुद्रादित्या उपरिष्वशम्भोऽग्रं चेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगोजितश्वजिद्यः इमन्नो यज्ञं विहवेजुषस्वास्य कुर्मो हरिवो मेदिनन्त्वा अग्नेर्मन्ये प्रथमस्य प्रचेतसोऽयं पाञ्चजन्यं भगवः समिन्दते विश्वस्यां विशिप्रविश्वासुं समीमहे तनो मुञ्चत्वगुम्भसः यस्येदं प्राणं निविशद्यते यदि यस्य जातं जलमानं च केवलम् स्तौम्यग्निं नादितो जोहवीमि सनो मुञ्चत्वगुम्भसः इन्द्रस्य मन्ये प्रथमस्य प्रचेतसो वृत्रघ्नस्गोपा उपमामुपागुः यो दाशुषः सुकृतो हवमुपगन्ता सनो मुञ्चत्वगुम्भसः यः सङ्क्रामन्नयति संवशीयुधेयः पुष्टानि सगुं सृजनित्रयाणि स्तौमीन्द्रन्नादितो जोहवीमि सनो मुञ्चत्वगुम्भसः मन्देवां मित्रावरुणादस्य वित्तकुं सत्यौजसा सुगुम्भणाय निरुदेते या राजानकुं सरतं यातमुग्राधानो मुञ्चतमागसः यो वागुं रथरुधिरश्मिः सत्यधर्मा विदुश्चरन्तमुपयाति दूषयन् सौमिमित्रावरुणानादितो जोहवीमि तौ नो मुञ्चतमागतः वायोः सवितुर्विदधानि मन्महे यावात्मन्वद्विकृतो यौ च रक्षसः
यो विश्वस्य परिभूपभूपतुस्तौ नो मुञ्चतमागतः उपश्रेष्ठा न आशिषो देवयो धर्मे अस्तिरन् सौमि वायुगुं सवितारन्नादितो जोगवीमितौ नो मुञ्चतमागतः प्रतीतमौरतीनामक्वभूतयेषु अङ्गमिष्टौ सुयमे विरश्वैः ययोर्वान् देवो देवेष्वनिचितमोजस्रौ नो मुञ्चतमागतः यजयातं भगतुं सूर्यायास्त्रिचक्रेण सकुंसतमिच्छमानौ स्तौमि देवावश्विनौ नादितो जोहवीमितौ नो मुञ्चतमागतः मरुतां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशूनुवे सुयमानूतये तेनो मुञ्चत्वेन सह दिग्ममायुधं वीडितं सरस्वद्दिव्यगुं शब्दभृतनासु जिष्णो स्तौमि देवान् मरुतो नादितो जोहवीमितेनो मुञ्चत्वेन सह देवानां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे आशूनुवे सुयमानूतये तेनो मुञ्चत्वेन सह यदिदं मा विशोचति पौरुषेयेन दैव्येन स्तौमि विश्वान् देवान्नादितो जोहवीमितेनो मुञ्चत्वेन सह अनुमोद्यानुमतिरन्वितनुमते त्वं वैश्वानरो न भूत्या पृष्ठो दिवि ये अग्रयेषामिते विरोचो विद्ये प्रतिष्ठे अपवतां वसूनां स्तौमिद्या वा पृथिवीनादितो जोहवीमितेनो मुञ्चतमगुं हसः उर्वी रोदसी हरिवक्तृणोदं क्षेत्रस्य पत्नी अधिनो ब्रूयातम् स्तौमिद्या वा पृथिवीनादितो जोहवीमितेनो मुञ्चतमगुं हसः यत्ते वयं पुरुषत्राय विष्टा विद्वागुं सच्चक्रमाकश्चनागः हृदीष्वस्मागुम् अधितेरनागाव्येनागुं श्रीकृष्णतो विश्वगग्ने यदा तद्वसवो गौर्यञ्चित्पदिशितायमुच्चलाय यत्राः ये वानुमस्प्रमुञ्चाव्यगुम्हः प्राताः यज्ञे प्रतरान्न आयुः समीचीनामासि प्राचीदिक्तस्यास्ते ज्ञेयपतयस्यो रक्षितायश्चाधिपतिर्यश्च भोक्ता ताभ्यां नमस्तौ नो मृडयतां देयं विस्मो यश्च नो द्वेष्टितं वाचमविदयतां योजस्विनीनामासि दक्षिणादिक्तस्यास्ते इन्द्रोऽधिपतिर्वृथा कुप्राचीनामासि प्रतीचीदिक्तस्यास्ते सोमोऽधिपतिस्वचो वस्तावानामास्युदीचीदिक्तस्यास्ते वरुणोऽधिपतिस्थिरश्चरादिरधिपतीनामासि मृगनीदिक्तस्यास्ते बृहस्पतिरधिपतिष्कृष्टो वशीनामासीयं दिक्तस्यास्ते यमोऽधिपतिः कल्माषग्रीवो रक्षितायश्चाधिपतिर्यश्च भोक्ता ताभ्यां नमस्तौ नो मृडयतां देयं दिष्मो यश्च नो द्वेष्टितं वाञ्चमिषे ददामि एतयो नामस्ततेषां वःपुरो गृहा अग्निर्वैषवस्सलिलो निर्वा नामस्ततेषां वो दक्षिणा गृहा पितरो वैषवस्सकरो वज्रिनो नामस्ततेषां वःपश्चाद्गृहा स्वप्नो वैषवो गक्वरो वस्तावानो नामस्ततेषां व उत्तराद्गृहा आपो वैषवः समुद्रो निवतयो नामस्ततेषां व उपरिगृहा वर्षं वैषवो वस्वान् द्रव्यानामस्तपार्थिवास्येषां वैगृहा अन्नं वैषवो निमिषो वातनामन्त्रेभ्यो वो नमस्ते नो मृडयत देयं दिष्मो यश्च नो द्वेष्टितं भोजं वे ददामि शतायुधाय शतवीर्याय शतोदये विमादिशाहे शतयो नः शरदो अजीतानिन्द्रो ने शततिर्तानि विश्वाः ये चत्वारः पदयो देवयाना अन्तराद्या वा पृथिवी वियन्ति तेषां यो अर्च्यानि मजीतिमावः तस्मै नो देवा परिदत्तेव सर्वे ग्रीष्मो हेमन्त उदनो वसन्तः शरद्वर्षासु विदन्नो अस्तु तेषां ऋतूनागुं शतशारदानां दिवाकरेषामवये स्याम तिरुवत्सराय परिवत्सराय संवत्सराय कृणुताभिरं नमः तेषां वयगुं सुमतौ यज्ञयानां जोगजीता अगता स्याम भद्रान्मश्रेयः समनैष्टदेवास्वयावसेन समशीमहित्वा समौमयो भूपितो आविशस्वसन्तो गायतनुवे स्यो नः भूतं भव्यं भविष्यत्वशक्स्वाहा नमरित्सामयदुर्वशक्स्वाहा नमो
गायत्री तृष्टुप्जगती वषट् स्वाहा नमः पृथिव्यन्तरिक्षं जौ वषट् स्वाहा नमो वायुः सूर्यो वषट् स्वाहा नमः प्राणो ज्ञानोपानो वषट् स्वाहा नमो वृष्टिर्वषट् स्वाहा नमः पिता पुत्रपौत्रो वषट् स्वाहा नमो भूर्भुवः सुवर्वषट् स्वाहा नमः इन्द्रो दधीयो प्रतिष्ठुतः जगान्नवतीर्णव जन्मश्वस्येभ्यः पर्वतेश्वरश्चम् तदभिरचर्यनामति अग्राहगोरमन्मत नामत्वष्टुरतीक्ष्यम् यथा चन्द्रमसो गृहे इन्द्रमित्रापिनो जगत् इन्द्रमध्ये विरक्षिणः इन्द्रं वाणीरमोचत इन्द्रैद्धर्यो सचाः सम्मिश्रआवचोजुषाः इन्द्रो वज्री हिरण्ययः इन्द्रो दीर्घाय चक्षसे आसूर्यगं रोहयद्दिवि विगोभिरद्रिमयेत् इन्द्रवादेषु नोहव सहस्रप्रदनेषु च उग्र उग्राभिरूतिभिः तमिन्द्रं वाजयामसि महेवृत्राय हन्तवे सवृषा वृषभो भुवत् इन्द्रः सदामने कृतः ओजिष्ठः सबलेहितः द्युम्नीश्लोकी स सौम्यः हिरावज्रो न संवृतः सबलो अनवच्युतः ववक्षुरुग्रो अस्तुतः चक्षुषो हेते मनसो हेते वाचो हेते ब्रह्मणो हेते यो माघायुरभिलासति तमग्ने मेन्यामेनिं कृणो यो मा चक्षुषा यो मनसा यो वाचा ब्रह्मणा घायुरभिलासति तया आग्ने त्वं मेन्या अमुमेनिं कृणो यत्किञ्चासौ मनसा यच्च वाचा यज्ञैर्जुहोतियजुषा हविर्भिः तन्मृत्युर्निर्वृत्या संविधानः पुरादिष्टादाहुतीरस्य हन्तो यातु धानानिर्वृतिरातु रक्षा एवस्य गन्धन्वेन सत्यम् इन्द्रेशिरा आद्यमस्य मत्नन्तो मातत्समृद्धि यशसौ करोति अन्वितेहं कृतकं हविः यो मे घोरमचीकृतः अपाञ्चौतौ वो बाहु अवनह्याम्यास्यम् अवनह्यामिते बाहु अवनह्याम्यास्यम् अग्ने देवस्य ब्रह्मणा सर्वं देवदिशं कृतम् पुरामृष्यवषट्कारात् यज्ञम् देवेषु नस्कृति स्विष्टमस्माकं भूयात् मास्मान् प्रापन्नरादयः अन्तिदूरे सतो अग्ने भ्रातृव्यस्याभिदासतः वषट्कारेण वज्रेण प्रत्यागुम् हन्निकृतामहम् यो मानक्तम् दिवा सायम् प्रातश्चान्नो निदीयते अद्यातमिन्द्रवज्रेण भ्रातृव्यम् वादयामसि प्राणो रक्षति विश्वमेतत् यर्यो भूत्वा बहुधा बहूनि स इत्सर्वम् व्यानशे यो देवो देवेषु विभूरन्तः आवृदूताक्षेत्रियद्वगद्वृषाः पवित्राणम् मनसोपशिक्षत अग्रम् देवानामिदमत्तनो हविः मनसश्चित्तेदम् भूतम् भव्यम् च गुप्यते तद्धि देवेष्वग्रियम् आनयेतु पुरश्चरम् सह देवैरिमगुम् हवम् मनश्रेयसि श्रेयसि कर्मणि यज्ञवलिन्धत् द्विषदाम् देवा इदगुम् हविः विराट् देवी पुरोहिता भव्यवादनवायिनी यया रूपाणि बहुधा वदन्ति वेषागुंसि देवाः परमे जनित्रेः सा नो विराडनपस्फुरन्ति वाग्देवी द्विषदामिदगुम् हविः चक्षुर्देवानाम् ज्योतिरमृतेऽन्यक्तम् अस्य विज्ञानाय बहुधा निधीयते तस्य सुम्नमशीमहि मानो आसीत् विचक्षणम् आयुरिन्दः प्रदीयताम् अनन्ता चक्षुषा वयम् जीवाज्योतिरशीमहि सुवज्योतिरुतामृतम् श्रोत्रेण भद्रमुदसंहन्ति सत्यम् श्रोत्रेण वाचम् बहुदोद्यमानाम् श्रोत्रेण मोदश्च महश्च श्रूयते श्रोत्रेण सर्वादिश आशृणोमि येन प्राच्या उददक्षिणा परीच्यै दिश शृण्वन्त्युत्तरात् तदिश्रोत्रम् बहुदोद्यमानम् अराङ्गने विपरिसर्वम् बभूव सिकुम्भे व्याघ्र उदया प्रतागौ ऋषिरत्नौ ब्राह्मणे सूर्येय इन्द्रय्या देवी सुभगा जजान सा न आगन्वर्चसा संविधाना या राजन्ये दुन्दुभावायदायाम् अश्वस्य क्रन्ध्ये पुरुषस्य वायौ
इन्द्रय्या देवी सुभगा जजान सा न आगन्वर्चसा संविधान या हस्तिनिग्रीपिनि या निरण्ये ऋषिरश्वेषु पुरुषेषु गोषु इन्द्रय्या देवी सुभगा जजान सा न आगन्वर्चसा संविधान रथे अर्षेषु वृषभस्य वाजे पर्जन्ये वरुणस्य सुष्मेः इन्द्रय्या देवी सुभगा जजान सा न आगन्वर्चसा संविधान राडसि विराडसि सम्राडसि स्वराडसि इन्द्राय त्वा तेजस्वते तेजस्वन्तग्श्रीणामि इन्द्राय त्वौजस्वतमोजस्वन्तग्श्रीणामि इन्द्राय त्वा पयस्वते पयस्वन्तग्श्रीणामि इन्द्राय त्वायुष्मद आयुष्मन्तग्श्रीणामि तेजोसि तत्ते प्रयच्छामि तेजस्वदस्तु मे मुखम् तेजस्वच्चिरो अस्तु मे तेजस्वान् विश्वतः प्रत्यङ्ग तेजसा संविवृद्धिमा ओजोसि तत्ते प्रयच्छामि ओजस्वदस्तु मे मुखम् ओजस्वच्चिरो अस्तु मे ओजस्वान् विश्वतः प्रत्यङ्ग ओजसा संविवृद्धिमा पयोसि तत्ते प्रयच्छामि पयस्वदस्तु मे मुखम् पयस्वच्चिरो अस्तु मे पयस्वान् विश्वतः प्रत्यङ्ग पयसा संविवृद्धिमा आयुरसि तत्ते प्रयच्छामि आयुष्मदस्तु मे मुखम् आयुष्मच्चिरो अस्तु मे आयुष्मान् विश्वतः प्रत्यङ्ग आयुषा संविवृद्धिमा इममग्न आयुषे वर्चसे कृति प्रियगुं रेतो वर्णसोमराजन् मा देवास्मा अदिते शर्म यच्छ विश्वे देवा जलदर्शिर्यदासत् आयुरसि विश्वायुरसि सर्वायुरसि सर्वमायुरसि यतो वातो मनोजवाः यतः क्षरन्ति सिन्धवः तासान् त्वा सर्वा साकुमृजा अभिषिञ्चामि वर्चसा समुद्र इवासि गह्मनाः सोम इवास्यराभ्यः अग्निरिव विश्वतः प्रत्यङ्ग सूर्य इव ज्योतिषा विभोः अपायो द्रवणे रसः तमहमस्माहुष्यायनाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपायौ रसः तमहमस्माहुष्यायनाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्माहुष्यायनाय पुष्ट्यैः प्रजननाय गृह्णामि अपायो यज्ञो रसः तमहमस्माहुष्यायनाय आयुषे दीर्घायुत्वाय गृह्णामि अहमस्मि प्रथमजातस्य पूर्वं देवेभ्यो अमृतस्य नाभिः यो मा ददाति सैदेव मावाः अहमन्नमन्नमदन्तमग्नि पूर्वमग्नेरभिदहत्यन्नम् यद्दौहासाते अहमुत्तरेषु व्यातमस्य पशवः सुजम्बम् पश्यन्ति धीरा प्रजनन्ति पाकाः जहाम्यन्नं जहाम्यन्यम् अहमन्नं वशमिच्छरामि समानमर्थं पर्येऽपि भुज्यते को मामन्नं मनुष्योदयेत पराके अन्नं नीलं लोकयेतते विश्वैर्देवैर्विदुर्भुक्तमन्नं यदप्यते यत्परोप्यते शततमीशा तनूर्मे बभूव महान्तौ चतु सकृद्बुद्धेन वप्रौ दिवं च विष्णीव दिवीं च साकं तत्संविवन्तो न मिनन्ति वेदसा नैतद्भूयो भवति नो कनीयः अन्नं प्राणमन्नमपानमाहुः अन्नं मृत्युं तमुजीवातुमाहुः अन्नं ब्रह्माणो जरसं वदन्ति अन्नमाहुः प्रजननं प्रजानाः मोघमन्नं विन्दते अप्रचेताः सत्यं ब्रवीमि वदयित्सदस्य नार्यमनं पुष्यति नो सखायम् केवलागो भवति केवलादि अहं मेघस्तनयन् वर्षन्नस्मि मामदन्त्यहमद्यन्यान् अहं सदमृतो भवामि मदादित्या अधि सर्वे तपन्ति देवीं वाचमजनयन्त यद्वाक् वदन्ति अनन्तामन्तादति निर्मितां महीं यस्याः देवाः दुर्भोजनानि एकाक्षराणि पिबतां षट्पदाञ्च वाचं देवा उपजीवन्ति विश्वे वाचं देवा उपजीवन्ति विश्वे वाचं गन्धर्वा पशवो मनुष्याः वाची मा विश्वा भुवनान्यर्पिता सा नो हवञ्जुषतामिन्द्रपत्नी वागक्षरं प्रथमजातस्य वेदानां मातामृतस्य नाभिः
सानो निशानोपयज्ञमागात् अवन्ति देवी सुभवामेऽस्तु यां ऋषयो मन्त्रकृतो मनीषिणः अन्वैच्छन् देवास्तपसाश्रमेण तां देवीं वाचकम् अभिषायजामहे सानो ददातु सुकृतस्य लोके चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीनि निहितानि गयन्ति दुरीयं वाचो मनुष्या वदन्ति श्रद्धयाग्निः समिद्यते श्रद्धया विद्यते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियगृश्रद्धे दतः प्रियगृश्रद्धे निदासतः प्रियं भोजेषु यज्वसो इदं उदितं कृति यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यज्वसो अस्माकमुदितं कृति श्रद्धां देवा यजमानाः वायुगोपा उपासते श्रद्धागं हृदययागूत्य श्रद्धया हूयते हविः श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परि श्रद्धागं सूर्यस्य निमृति श्रद्धे श्रद्धापये नमः श्रद्धा देवाननिवस्ते श्रद्धा विश्वमिदं जगत् श्रद्धां कामस्य मातरम् हविषा वर्धयामसि ब्रह्मयज्ञानं प्रथमं पुरस्तात् विसीमतः सुरुचो वेदावः स बुद्धिया उपमा अस्य विष्टाः सतश्च योनिमसदश्च विवः पिता विराजा वृषभो रयीणाम् अन्तरिक्षं विश्वरूप आविवेश तमर्कैरभ्यच्छन्ति वत्सं ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवा न जनेत् ब्रह्म विश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठं तेन कोर्वति स्पर्धितुं ब्रह्मन् देवास्त्रयस्त्रिगुंसत् ब्रह्मन्निन्द्र प्रजापति ब्रह्मणः विश्वा भूतानि नाभीवान्तः समाहिता सहस्र आशा प्रचरन् त्वग्नयः इमन्नो यज्ञं नयतु प्रजानन् घृतं विन्वन्नचरकुं सुवीरम् ब्रह्म समिद्मवत्याहुदीनाम् आगावो अन्मन्नुदवग्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजापति पुरुरूपादिशस्युः इन्द्राय पूर्वीर्षसो दुहानाः इन्द्रो यज्वने प्रणते च शिक्षति उपेत्तदादिनः स्वं मुषायति भूयो भूयो रैमिदस्य वर्धयन् अभिन्ने किल्ले निददानि देवयुम् न दानशन्ति न सार्वाः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः सजना स इन्द्रः इच्छामि हृदा मनसा चिदिन्द्रम् यूयं गावो मेतयता कृशञ्चित् अश्लीलं चित्कृणुता सुप्रतीकम् भद्रं गृहं कृणुत भद्रवाचः बृहद्वो मय उच्यते सभासु प्रजापती सूर्यवसगुं मृशन्तीः शुद्धा आपसुस्प्रवाणे पिबन्तीः मावस्तेन ईशतमागशगुंसः परिवो हेति रुद्रस्य विद्यात् उपेदमुपवर्षणम् आशुगोषु अवृक्षराम् उवर्षवस्य रेतसि उपेन्द्रतवसीव्ये तासूर्या चन्द्रमसा विश्ववृत्तमामहरे तेजो वसुमद्राजतो दिवि सामात्मानाचरतः सामचारिणाः ययोर्व्रतन्नमे यातु देवयोः उभावन्तौ पर्यादाज्ञाः दिवो न रश्मीकृस्तऋतोऽभ्यर्नवे उभा भुवन्ति भुवना कविक्रतो सूर्यानचन्द्राचरतो हतामति पतीर्घ्नौ विश्वविदा उभारिवा सूर्या उभा चन्द्रमसा विचक्षणा विश्ववारा परिभो भावरेण्या तानो वदं मतिमन्ता महिप्रदा विश्ववपरि प्रदरणाकरन्ता सुवर्विदा दुषे भूतिरश्मि सूर्या हि चन्द्रावसुत्वेष दर्शता मनस्विनो भानुचरतोऽनुसन्दिवम् अस्य श्रवो नद्यः सप्तभिप्रति द्यावाक्ष्यामा पृथिवी दर्शनं बहुः अस्मे सूर्या चन्द्रमसा विचक्षे श्रद्धेकमिन्द्रचरतो विचतुरम् ऊर्वापरं चरतो माययैतो शिशो क्रीडन्तो पर्यातो अध्वरम् विश्वान्यन्यो भुवना विषष्टे ऋतूनन्यो विदधज्जायते पुनः
राजाः यासां देवा शिवेन चक्षुषा पश्यत आपो भद्रा आदिपश्यामि नासदासीत् नो सदासीत् तदानीः नासीत् रजो नो व्योमा परो यत् किमावरी वक्कुहकस्य शर्मन् अम्बः किमासीत् गहनं गभीरम् न मृत्युरमृतं तर्हि न रात्र्या अन्नः आसीत् प्रकेदः आनीतवादग्रस्वदया तदेकम् तस्मात् धान्यं न परः किञ्चनास तमः आसीत् तमसा गूढमग्रे प्रकेतम् सलिलकं सर्वमायितम् तुच्छेनापवीतं यदासीत् तमसकर्मणिना जायतैकम् कामस्तदग्रे समवर्ततादि मनसो रेतप्रथमं यदासीत् स्वतो बन्धुमसति विरविन्दन् हृदि प्रतीक्षा कवयो मनीषा तिरश्चीनो विगतो रश्मिरेषाम् अधस्विदासी गुरुहरिस्विदासी वेदोदा आसन् महिमान आसन् स्वधा अवस्था प्रयति परस्तात् को अर्धा वेदक इह प्रवोचत् कुत आजाता कुतयं विसृष्टिः अर्वान् देवा अस्य विसर्जनाय अथा को वेद यतः बभूव इयं विसृष्टिर्यतः बभूव यदि वा ददे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सोऽङ्गवेद यदि वा न वेद किङ्कृस्विद्वनं खलु सदृशः यतोऽद्या वा पृथिवी निष्ठचक्षुः मनीषिणो मनसा पृच्छते तदत् यदव्यतिष्ठद्भुवनानि धारयन् ब्रह्मवनं ब्रह्म सवृक्ष आसीत् यतोऽद्या वा पृथिवी निष्ठचक्षुः मनीषिणो मनसा बिभ्रवीमिव ब्रह्माद्यतिष्ठद्भुवनानि धारयन् प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विनाः प्रातर्भगं भूषणं ब्रह्मणस्पतिम् प्रातः सोममुदरुद्रगुं हुवेम प्रातर्जितं भगमुद्रगुं हुवेम वयं पुत्रमदितेर्यो विदत्ता आद्रश्चिद्यं मन्यमानस्तुरश्चित् राजा चिद्यं भगं पक्षीत्याह भगप्रणेतर्भगसत्यराजः भगेमां धियमुदमदन्नः भगप्रणो जनयगो विरश्वैः भगप्रणोर्वन्दस्याम उदेदानीं भगवन्दस्याम उत प्रवित्व उदमध्ये अन्नाः उतोदिता भगवन् सूर्यस्य वयं देवानागुं सुमतौ स्याम भग एव भगवागुं अस्तु देवाः तेन वयं भगवन्तस्याम तन्त्वा भग सर्वैभ्यो हरीमि स नो भग पुरयेता भवेह समध्वरायो दशो नमन्त दधिक्रावे वसुजये पदाय अर्वाचीनं वसुविदं भगन्नः तदमिवाश्वावारिणा वहन्तु अश्वावदीर्घोमदीर्न उषासः वीरवती सदमुञ्चन्तु भद्राः घृतन्तु वाना विश्वतः प्रवीणाः यूयं वादस्वस्तिभिः सदा नः अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां चक्षणम् अभिलासञ्जुहोदन यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि चत्वारः स कृत्तिकाभिरपि सम्वसानः अग्निर्नो देवः सुविदे दधातु प्रजापते रोहिणी वेदुपत्नीः विश्वरूपा पृथिवी चित्रभानुः सा नो यज्ञस्य सुविदे दधातु यथा जीवेम शरदः सवीराः रोहिणी देव्युदगात् पुरस्तात् विश्वारूपाणि प्रतिमोदमाना प्रजापतिगुं हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् सोमो राजा मृगशीर्षेण आगन् शिवं नक्षत्रं प्रियमस्य धाम आप्यायमानो बहुधा जनेषु रेतः प्रजां यजमाने ददातु यत्ते नक्षत्रं मृगशीर्षमस्ति प्रियगुं राजन् प्रियतमं प्रियाणाम् तस्मै ते सोम हविषा विधेम शन्नयेदिद्युपदे शञ्चतुष्पदे आर्द्रया रुद्रः प्रथमानयेति श्रेष्ठो देवानां पतिरग्नियानां नक्षत्रमस्य हविषा विधेम मानः प्रजागुं वीरिशं मोदवीरान् एति रुद्रस्य परिणो वृणक्तु आर्द्रा नक्षत्रं विशदागुं हविर्नः प्रमुञ्चमानौ दुरितानि विश्वाः
शृणोतु पुनर्वसूनः पुनरेतान्यज्ञम् पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो अभिषा यजामः ये वाददेव्यतिरनर्वा विश्वस्य भद्री जगतप्रतिष्ठा पुनर्वसु हविषा वर्धयन्ति प्रियं देवानामप्येतुपादः बृहस्पतिः प्रथमं जायमानः तिष्यं नक्षत्रमपि सम्बभूव श्रेष्ठो देवानां कृतनासु जिष्णुः दिशो न सर्वा अभयन्नो अस्तु दिश्यं पुरस्तादुमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् बाधेतान्वेषो अभयकृतान् सुवीर्यस्य वरयस्याम इदगं सर्पेभ्यो हविरस्तु जुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि उपभूता पितरो ये मगासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमागमिष्टाः स्वदाभिर्यज्ञं प्रयतं द्विषन्ताम् ये अग्निदग्धाः ये मुल्लोकं पितरः क्षयन्ति यागश्च विद्मयागुंकुशनः प्रविद्म मघासु यज्ञकं सुकृतं द्विषन्ताम् कवाम्पदि फल्गुनीनामसित्वं तदर्यमन्वरुणमित्रचारो तन्त्वाभयगुं करिकारगुं सनीनां जीवा जीवन्तमुपसंविशेम ये नेमा विश्वा भुवनानि सञ्जिता यस्य देवा अनुसंयन्ति चेतः अर्यमा राजा जलस्तु विष्मान् फल्गुनीनां वृषभोरोरवीति श्रेष्ठो देवानां भगवो भगासि तत्त्वाविदुः फल्गुनीशस्य कवितात् अस्मभ्यं चक्रमजरगुं सुवीर्यम् गोमदश्ववधुपसन्नुदेह भगो भदाता भगयित्रदाता भगो देवी फल्गुनीराविवेश भगस्येत्वं प्रसवं गमेम यत्र देवैः सतमादं मदेम आयातु देवः सवितोपयातु हिरण्ययेन समुदारतेन वहनहस्तकं सुभगं विद्मनापदं प्रयच्छन्दं पौरिं पुण्यमच्च हस्तप्रयच्छत्वमृतं वसीयः दक्षिणेन प्रतिगृह्णीमयेन दातारमद्य सविता विधेय यो नो हस्ताय प्रसुवादियज्ञं त्वष्टा नक्षत्रमभ्येति चित्रां शुभबन्धसंयुवतिगुं रोचमानां निवेशयन्नमृगात्मत्याविश्च रूपाणि विमुक्तं भुवनानि विश्वाः तन्नस्पष्टादुचित्रा विशष्टां तन्नक्षत्रं भूरिदा अस्तु मह्यम् तन्न प्रजां वीरवतीगुं सनोतु गोभिर्नो अश्वैः समनक्तु यज्ञम् वायुर्नक्षत्रमभ्येति निश्याः दिग्मशृङ्गो वृषभोरोरुवाणः समीरयन् भुवनामातरिष्वाः अपद्वेषागुं सिनुततामराणीः तन्नो वायुस्ततु निष्ठ्या शृणोतु तन्नक्षत्रं भूरिदा अस्तु मह्यम् तन्नो देवासो अनुजानन्तु कामम् यथा तरेम दुरितानि विश्वाः दूरमस्मच्चत्रवो यन्तु भीताः तरिन्द्राग्निकृणतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्नी विशाखे श्रेष्ठामिन्द्राग्नि भुवनस्य गोपौ द्विषूषस्रधूरपहातमानौ अपक्षुतन्वततामरातिं पूर्णा पश्चादुतपूर्णा पुरस्तात् उन्मध्यतः पौर्णमासी जिगाय तस्यां देवा अतिसंवसन्तः उत्तमेनाकैरमादयन्तां पृथ्वी सुवर्चा युवतिः सजोषाः पौर्णमासुरगाक्षोपमाना आप्याययन्ति दुरितानि विश्वाः पुरुन्तु यजमानाय यज्ञम् हृद्यास्महव्ये नमसोपसद्य मित्रं देवं मित्रधेयन्नो अस्तु अनुराधानि हविषा वर्धयन्तः शतञ्जीवेव शरदः समीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधा शैल्यवदन्ति तन्विन्द्रयेति पतिर्देवयानैः हिरण्यैर्विगतैरन्तरिक्षे इन्द्रो ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रं वृत्रतूर्ये ददार तस्मिन् वयममृतं दुहानाः सुदन्तरे मधुरितं तुरिष्टिं पुरन्दराय वृषभाय कृष्णवे अषाढाय सहमानाय वीरुजे इन्द्र
नक्षत्रं पशुभिः समर्थम् अहर्भूयात् यजमानाय मह्यम् अहर्नो अद्य सुविदे ददातु मूलं नक्षत्रमिति यद्वदन्ति पराचीं वाचा निवृत्तिं नुदामि शिवं प्रजायै शिवमस्तु मह्यम् या दिव्या आपमयसा सम्बभूवुः या अन्तरिक्षमुदवार्तिवीर्याः या सामषाढा अनुयन्ति कामम् तानः पश्यद्भिस्यो न भवन्तु याश्च गोप्या याश्च नाद्याः समुद्र्याः याश्च वैशन्ती वृषप्रासचीर्याः या सामषाढा मधुभक्षयन्ति तानः पश्यद्भिस्यो न भवन्तु तन्नो विश्वे उपशृण्वन्तु देवाः तदषाढा विषयन्तु यज्ञम् तन्नक्षत्रं प्रदतां पशुभ्यः कृषिर्वृष्ट्ययजमानाय कल्पताम् शुभ्राः कन्या इव तयः सुवेशसा कर्मकृतः सुकृतो वीर्यावतीः विश्वान् देवान् रविषा वर्धयन्तीः अषाढा कामोपयान्तु यज्ञम् यस्मिन् ब्रह्माभ्यजयत् सर्वमेतत् तं च लोकमिदमो च सर्वम् तन्नो नक्षत्रमभिजिद्विजित्य श्रियन्तदात्मगृहीयमानम् उभौ लोकौ ब्रह्मणा सञ्जितेमौ तन्नो नक्षत्रमभिजिद्विचष्टाम् तस्मिन् वयं पृतना संजयेम तन्नो देवासो अनुजानन्तु कामम् शृण्वन्ति श्रोणामृतस्य गोपान् पुण्यामस्या उपशृणो विवाचम् महीं देवीं विष्णुपत्नीमजूर्यां प्रतीचीमेनागुं हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तच्छ्रोणैश्रव इच्छमाना पुण्यकृश्लोकं यजमानाय कृण्वति अष्टौ देवा वसवः सोम्यासः चतस्रो देवी रजराः स्वरिष्ठाः ते यज्ञं पान्तु रजतः परस्तात् संवत्सरेण स्वस्ति यज्ञन्नः पान्तु वसवः पुरस्तात् दक्षिणतो विनन्तु स्रविष्ठाः पुण्यन्नक्षत्रमपि संविशाम मानो अरातिरकशुंशागन् क्षत्रस्य राजा वर्णोऽधिराजः नक्षत्राणां शतविषद्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः शतकं सहस्रावेशजानि दत्तः यज्ञं नो राजा वरुण उपयातु तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रकं शतविषजुषाणं दीर्घमायुः प्रतिदद्भेषजानि अजयेकपातुलकात् पुरस्तात् विश्वाभूतानि प्रतिमोदमानः तस्य देवा प्रसंयन्ति सर्वे प्रोष्ठपदासो अमृतस्य गोपाः विभ्राजमानः सविधान उग्रः आन्तरिक्षमरुगतकन्त्या तगुं सूर्यं देवमजमेकपादम् प्रोष्ठपदासो अनुयन्ति सर्वे अहिर्बुद्धियः प्रथमानयेति श्रेष्ठो देवानामुपमानुषाणाम् ब्राह्मणा सोमवा सोम्यासा प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वार एकमविकर्मदेवाः प्रोष्ठपदासीयां वदन्ति ते बुद्धियं परिषत्यग्रस्तुवन्तः अहिगुं रक्षन्ति नमसोपसत्य पूषा रेवत्यन्वेति पन्थाः पुष्टिपदी पशुभा वाचकस्यौ इमानि अव्यापयताजुषाणा सुगैर्नो यानैर्वयातां यज्ञम् शूद्रान् पशून् रक्षतु देवदीनः गावो नो अश्वाकुम् अन्वेतु पूषा अन्नतुं रक्षन्तौ बहुधा विरूपम् वाचकुं सनुतां यजमानाय यज्ञम् तदश्विनामश्रुयुषोपयातां शुभमङ्गविष्टौ सुयमे विरश्वैः स्वनक्षत्रकं हविषा यजन्तौ मध्वा सम्पृक्तौ यजुषा समक्तौ यौ देवानां विशजौ हव्यवाहौ विश्वस्य दूतामृतस्य गोपौ तौ नक्षत्रं जुषाणोपयातां शुभमोऽश्विभ्यां तृणमोऽश्वयुभ्याम् अवभाप्मानं धरणीर्वहन्तु तद्यमो राजा भगवान् यजशान् लोकस्य राजा महतो महानिः सुगन्धः पन्थामलयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रकम् अभिषायजाम अवभाप्मानं धरणीर्वहन्तु निवेशनी सङ्गमनी वसूनां विश्वारूपाणि वसून्यावेशयन्ति सहस्रपोषकं शुभगारराणासानागन्धर्चसा संविधाना यत्ते देवा अदुर्भागते यममावास्ये
संवसन्तो महित्वा सानो यज्ञं पिबृहि विश्ववारेव इन्नो देहि सुभगे सुवीरम् नवो नवो भवति जायमानोऽन्नान् केतुर्षदामेत्यग्रे भागं देवेभ्यो विददाद्यायन् प्रचन्द्रमाः स्थिरति दीर्घमायुः यमादित्या अरुंशुमाप्यायन्ति यमक्षितमक्षितयः पिबन्ति येन नो राजा वरुणो बृहस्पतिराप्यायन्तु भुवनस्य गोपाः ये विरूपे समनसा संयन्ति समानन्दन्तु परिराधनादे विभो प्रभो अनुभो विश्वतो भुवे तेनो नक्षत्रे हवमागमेतम् वयं देवी ब्रह्मणा संविधानाः सुरत्नासो देववीतिं ददानाः अहोरात्रे हविषा वर्धयन्तः अधिपाप्मानमधिमुक्त्यागमेम प्रत्युपदृश्यायति युच्छन्ति दुहितादिवः अपो मही वृणते चक्षुषा तमो ज्योतिष्णुमोति सूनरीः उदुश्रिया सदते सूर्यः सजा बुद्ध्यन्नक्षत्रमच्चिमत् तवेदृशो विषि सूर्यस्य संभक्तेन गमेमहि तन्नो नक्षत्रमच्चिमत् भानुमत्येज उच्चरत् उपयज्ञमिहागमत् प्रनक्षत्राय देवाय इन्द्रायेन्दुं हवामहे सनः सविता सुवर्चनिं पुष्टितां वीरवत्तमम् उदुत्यं चित्रम् अधिकृन्न उदुष्यन्महीमूषु मातरम् इदं विष्णुर्व्रतद्विष्णुः अग्निर्मूर्धा भुवः अनुनोऽन्त्यानुमतिरन्वितन्मते त्वम् अभ्यवादं विशिष्टम् अग्नये स्वाहा कृत्तिकाभ्य स्वाहा अम्बायै स्वाहा रुगायै स्वाहा निदध्यै स्वाहा भ्रयन्त्यै स्वाहा मेघयन्त्यै स्वाहा वर्षयन्त्यै स्वाहा शुभ्रीकायै स्वाहा प्रजापतये स्वाहा रोहिण्यै स्वाहा रोचमानायै स्वाहा प्रजाभ्य स्वाहा सोमाय स्वाहा मृगशीर्षाय स्वाहा इन्वराभ्य स्वाहोषधीभ्य स्वाहा राज्याय स्वाहा विजित्यै स्वाहा रुद्राय स्वाहा द्रायै स्वाहा बिम्बमानायै स्वाहा पशुभ्य स्वाहा आदित्यै स्वाहा पुनर्वसुभ्यां स्वाहा भूत्यै स्वाहा प्रजात्यै स्वाहा बृहस्पतये स्वाहा दिशाय स्वाहा ब्रह्मवत्सलाय स्वाहा सर्वेभ्य स्वाहा श्वेताभ्य स्वाहा गन्धशोचेभ्य स्वाहा पितृभ्य स्वाहा मघाभ्यः स्वाहा नगाभ्य स्वाहा गदाभ्यः स्वाहा रुद्रदीभ्य स्वाहा अर्यम्मे स्वाहा फल्गुनीभ्यः स्वाहा पशुभ्य स्वाहा भगाय स्वाहा फल्गुनीभ्यः स्वाहा श्रेष्ठाय स्वाहा सवित्रे स्वाहा हस्ताय स्वाहा गदते स्वाहा प्रणते स्वाहा प्रयच्छते स्वाहा प्रयम्पते स्वाहा त्वष्ट्रे स्वाहा चित्रायै स्वाहा चैत्राय स्वाहा प्रजायै स्वाहा वायवे स्वाहा निश्चायै स्वाहा कामचाराय स्वाहा विजित्यै स्वाहा इन्द्राग्निभ्याग स्वाहा विशाखाभ्याग स्वाहा श्रेष्ठाय स्वाहा विजित्यै स्वाहा पौर्णमास्यै स्वाहा कामाय स्वाहा कृत्यै स्वाहा मित्राय स्वाहा दूरादेभ्य स्वाहा मित्रदेयाय स्वाहा विजित्यै स्वाहा इन्द्राय स्वाहा ज्येष्ठाय स्वाहा ज्येष्ठाय स्वाहा विजित्यै स्वाहा प्रजापतये स्वाहा मूलाय स्वाहा प्रजायै स्वाहा अद्य स्वाहा षाढाभ्य स्वाहा समुद्राय स्वाहा कामाय स्वाहा अभिजित्यै स्वाहा विश्वेभ्यो देवेभ्य स्वाहा षाढाभ्य स्वाहा अमरवैयाय स्वाहा जित्यै स्वाहा ब्रह्मणे स्वाहा विजिते स्वाहा ब्रह्मलोकाय स्वाहा विजित्यै स्वाहा विष्णवे स्वाहा श्रोणायै स्वाहा श्लोकाय स्वाहा श्रुताय स्वाहा वसुभ्य स्वाहा श्रेष्ठाभ्य स्वाहा अग्राय स्वाहा परीत्यै स्वाहा वरुणाय स्वाहा शतभिषगे स्वाहा
भेषजेभ्यः स्वाहा अजायैकपदे स्वाहा प्रोष्ठपदेभ्यः स्वाहा तेजसे स्वाहा ब्रह्मवर्चसाय स्वाहा अहये बुद्धियाय स्वाहा प्रोष्ठपदेभ्यः स्वाहा प्रतिष्ठायै स्वाहा ऊष्णे स्वाहा रेवत्यै स्वाहा पशुभ्यः स्वाहा अश्विभ्यः स्वाहा अश्वभ्यः स्वाहा श्रोत्राय स्वाहा श्रुत्यै स्वाहा यमाय स्वाहा पवर्णीभ्यः स्वाहा राज्याय स्वाहा विजित्यै स्वाहा अमावास्यायै स्वाहा कामाय स्वाहा गत्यै स्वाहा चन्द्रमसे स्वाहा प्रतीदृश्यायै स्वाहा अहोरात्रेभ्यः स्वाहा मासेभ्यः स्वाहा मासेभ्यः स्वाहा ऋतुभ्यः स्वाहा संवत्सराय स्वाहा अन्ने स्वाहा रात्र्यै स्वाहा अधिमुख्यै स्वाहा उषसे स्वाहा व्युष्ट्यै स्वाहा व्यूषिष्यै स्वाहा व्युष्यन्त्यै स्वाहा व्युष्टायै स्वाहा नक्षत्राय स्वाहोदेशरे स्वाहा उद्यते स्वाहोदयाय स्वाहा हरसे स्वाहा भरसे स्वाहा राजसे स्वाहा तेजसे स्वाहा तमसे स्वाहा ब्रह्मवर्चसाय स्वाहा सूर्याय स्वाहा नक्षत्रेभ्यः स्वाहा प्रतिष्ठायै स्वाहा आदित्यै स्वाहा प्रतिष्ठायै स्वाहा विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहा दधिक्राविणो अकारिशं विष्णोरस्वस्य वाजिनः सुवर्णिमोकाकरत्रणायुगं चिराजते आपोहिष्टामयो भुवस्तान ऊर्जे दातन महेरणाय चक्षसे यो वश्यवतमोदस्य पस्य वाजय देहनः उषतीरिव मातरः तस्मा अरङ्गमावो यस्य क्षयाय जिन्वतः आपो जनयता जनः उत्तमं वर्णपाशमस्मदवादमं विपद्यमग्रश्रदाय अधा वयमादित्यं व्रजेतवानागसो अदितये स्याम अस्तग्नाद्यावृषभो अन्तरिक्षमपि नीतपरिमाणं पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वेत्तानि वरुणस्य व्रतानि यत्किञ्चेदं वरुणदैत्ये जने विद्रोहं मनुष्याश्चरामसि असिद्धीयत्तव धर्मायुयोऽपि ममानस्तस्मादेन सो देवरीरिषः किल वासो यत्र विपुर्नदीवी यद्वागा सत्यमुदयन्न विद्वान् सर्वादा विश्वनिधिरेव देवादा ते स्याम वरुणप्रियासः अवदेहेनो वरुण नमो विरवयज्ञे विधीमहे हविर्भिः क्षयन्नस्वभ्यमसुरप्रचेतो राजन्नेनागुं शिशिष्यतक्रियाणि तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेन बोध्युरुषगुं समानमायुप्रमोषीः हिरण्यवर्णा सुजय पावकाया सुजातः कश्यपो यास्विन्द्रः अग्नीया गर्भं दधिरे विरूपास्तान आपश्यभ्यस्यो न भवन्तो या साधुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यञ्जनानां मधुश्रुतश्रुतयो या पावकास्तान आपश्यभ्यस्यो न भवन्तो यासां देवादिविगृह्णन्ति पक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्दन्ति शुक्रास्तान आपश्यग्रस्यो न भवन्तो शिवेन मा चक्षुषा पश्यदा पश्यवया तनुवोपस्पृशतत्वचं मे सर्वागुम् अग्निगुं रक्षुषतो हुवेवो मयि वच्चो बलमोजो निदस्ता पवमानसुवचनः पवित्रेण विदर्शनये यः पोदास पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्वहायवः जातवेदः पवित्रवदे पवित्रेण पुनाहि मा शुक्रेण देवदीक्यते अग्ने कृत्वा क्रतुमुम्रो यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरा ब्रह्मणेन मुनीमहे उवाभ्यां देवसमिरः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागाते यस्यैव सर्वो वीतपृष्ठाः तया वदन्तः सर्वाद्येषु वयकृस्यामवयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु पादप्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः
वृतावरी यज्ञे वा पुनीनां बृहद्भिः सवितस्त्रिभिः वरशिष्टैर्देवमन्मभिः अग्ने रक्षैः पुनाहिमा येन देवा पुनरा येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्ममुनिमहे यः पापमानीरध्येति ऋषिभिः संवृतगुण्वसं सर्वगुं सबूतमश्नादि स्वनिधं मातरिश्वना पावमानेभ्यो नद्येति ऋषिभिः संवृतगुण्वसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूतकं पावमाने स्वस्तयनीः सुदुगाहि मयस्पतीः ऋषिभिः संवृतो रसः ब्राह्मणे शौनकं निदं पावमाने द्विषन्तुनः इमं लोकमतो अमं कामान् समर्दयन्तु नः देवीर्देवैः समावृताः पावमाने स्वस्तयनीः सुदुगाहि मृतश्रुतः ऋषिभिः संवृतो रसः ब्राह्मणे शौनकं निदं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोऽध्यापकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म मुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमः स्वस्त्या वरुणः समीच्याः यमो राजा प्रमनाभिपुनातु मां जातवेदा मोर्जयन्त्या पुनातु भूर्भुवस्वः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 यो ब्रह्मा ब्रह्मण उच्चार प्राणैः शिरकृत्तिवासाः पिनाकी ईशानो देवस्य आयुर्ददातु तस्मै योमि हविषा कृतेन विभ्राजमानः शरीरस्य मध्यात् रोचमानो धर्मचर्य आगात् समृत्युवाचानमनुद्य घोरानिहायुषेणो कृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्नीषु ब्रह्मय्यमाददात् पुरुरूपं च यन्तं सुवर्णं वग्रहमत्तमर्चं तमायुषे वर्धयामो कृतेन श्रियं लक्ष्मीमौबलानं विकाङ्कां शक्तिं च यामिन्द्रसेनेत्युदाहुः तां विद्यां ब्रह्मयोनिगुं स्वरूपामिहायुषे तर्पयामो कृतेन दाक्षायण्यः सर्वयोन्यस्य योन्यः सहस्रशो विश्वरूपादिरूपाः ससूरवः समलयस्य यूद्या आयुषेणो कृतमिदं जुषन्ताम् दिव्यागणा बहुरूपाः पुराणा आयुष्यिलो न प्रमथन्तु वीरान् तेभ्यो जुहोमि बहुधा कृतेन मानप्रजागुं वीरिशोमोद वीरान् एकः पुरस्तादेदं बभूव यतो बभूव भुवनस्य गोपाः यमप्येति भुवनगंसाः पराये स नो हविर्दुर्गमिहायुषे तु देवः वसूनृदानादित्यान् मरुदोदहाद्यान् विभून् यक्षान् गन्धर्वागश्च पितृगश्च विश्वान् भृगून् सर्वागश्चान्यरसोद सर्वान् कृतगुं भूत्वा स्वायुष्यामनयाम शश्वते विष्णोत्पन्नो अन्धमः शर्म यच्च सगत्य प्रयेधारा मधुश्च्युत उत्सन्तु करहे अक्षिरम् ॐ शान्तिः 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 जातवेदसे सुनवामसोमराधी यतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानादेव सिन्धुं दुरितात्यग्निः कामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाः दुर्गान् देवीं शरणमहं प्रपद्ये सुकरशकरसे नमः आग्ने त्वं वारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वाः ऊश्च पृथ्वी बहुलान उर्वी भवातोकाय तनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुर्ननाभादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविदातनूनाः रुदराजितकुं सामानमुग्रमग्निगुं भुवे परमात् सदस्तात् स्तनः परिषदति दुर्गाणि विश्वाक्षामद्देवो अधिदुरितात्यग्निः प्रत्योषिकमेभ्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्व स्वभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीं लोकैरवादयन्ताम् कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्
स्वर्णां हरिणीं सुवर्णरजतसजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं काकश्वं पुरुषानहम् अश्वभूतां रथमध्यां हस्तिदानप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी श्रुतां कांसोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे श्रियां पद्मवर्णां कामिहोपक्वये श्रियं चन्द्रां प्रभासां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं चरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च वाक्या लक्ष्मीः उपैमान् देवसः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुदने गृहात् गन्धद्वारान्तुरादर्शान् नित्यपुष्टान् करीषिणीः ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपस्सृजन्तु स्निग्धानि चित्तैरवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यस्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् मेधा देवी दुषमाना नागात् विश्वाची भद्रा सुमनस्य वारा त्वया जुष्टानुगमाना दुरुक्तान् बृहत्वदेव विदते सुवीराः त्वया जुष्टनिषद्भवति देवि त्वया ब्रह्मागतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्पद्रविणो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उभावा दत्तां पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवीं मेधा सरस्वती सामां मेधा सुरभिर्जुषतां स्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगदीजगम्या ऊर्जस्वती वयसा पिङ्गमाना सामां मेधा सुप्रतीकाजुषङ्गां मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयि इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो प्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् ॐ शान्ति शान्ति शान्तिः आभिर्यदतो न पूर्णमाप्याय हरिगो वर्तमानः यदा स्तोतृभ्यो महि गोत्रा रुजासि भूयिष्ठभाजो अदते स्याम ब्रह्म प्रावादिष्म तन्नो माहासीत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ